नमो नमः सर्वेभ्यः। ओम सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम्, पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। गतकक्षायाम् अस्माभिः यद्यदधीतं तत् विषये साक्षात् लघुसिद्धान्तकौमुदीं प्रदर्शयामि। वृद्धिरादैच् वृद्धिरेचि इत्यादीनि सूत्राणि अस्माभिः पठितानि। ततः एङ्गपदान्तादति इत्यपि एकं सूत्रम् अधीतम् आसीत्। तस्य अपवादात्मकम् इदं सूत्रम् इत्येधत्युत्सु इति। एतस्य अर्थः कः इति चेत् अवर्णात्। यदि पूर्वस्मिन् पदे पूर्वनिमित्ते यदि अकारान्तः शब्दः वर्तते, तस्मात् परे यदि इण्गतौ धातौ वर्तते, तस्यापि कीदृशं रूपम् इति चेत् एजाद्योः इति द्विवचनान्तं रूपं तैः विशेषणत्वेन उपयुक्तम्। एति एधत्योः इति द्विवचनान्तम् अस्ति इति कृत्वा एजाद्योः। सः इण्गतौ धातौ तथा एध धातौ कीदृशं स्यात् इति चेत् एजादि स्यात्। यदि तादृशः कश्चन धातु एति धातु अग्रे आगच्छति, एधति धातु अग्रे आगच्छति चेत् तत्र पूर्वपरयोः वृद्धिरेकादेशः भवति इति एकः अर्थः। अवर्णात् उठी च परे पूर्वपरयोः वृद्धिरेकादेशः इति अपरः अर्थः। द्वेधा अथवा त्रेधा, actually we can divide this sutra into three, like avarnat एजादि एति परे सति पूर्वपरयोः वृद्धिरेकादेशः स्यात् इति एकम्। अवर्णात् एजादि एधतेः अथवा सप्तमी क्रियते चेत् एधति परे सति एजादि एधति परे सति वृद्धिरेकादेशः स्यात् इति द्वितीयः अर्थः। अवर्णात् उठी च परे इति तृतीयः अर्थः। पूर्वपरयोः वृद्धिरेकादेशः स्यात्। तेन उपैति उपैधते पृष्ठौहः इति साधितम्। एजाद्योः किम् एजादि इति पदं किमर्थं स्थापितं चेत् तत्र इण्गतौ धातोः बहूनि रूपाणि भवन्ति। एति इतः अन्ति यन्ति। तत्र यदि एच् नाम एकारत्वम् ओकारत्वं नास्ति चेत् किम् इति प्रश्नः। यदि एजाद्योः इति पदं न स्थाप्यते चेत् उप प्लस् इतः इति द्विवचनान्तं रूपं तत्रापि वृद्धि भविष्यति, तत्तु अनिष्टं। तथा अनिष्टं रूपम् अस्माभिः न इष्यते इति कृत्वा तत्र गुण एव भवेत्। उपेतः तत्र गुणः एव भवेत्। कस्मात् तत्र एजादित्वं नास्ति इति कृत्वा वृद्धिः न भविष्यति। तथैव मा भवान् प्र प्लस् इदिधत्। इदिधत् इति वस्तुतः एध धातोः रूपं भवति। इदिधत् इति तत्र तु एजादित्वं नास्ति, इ वर्तते अधुना इति कृत्वा तत्र वृद्धिः न प्राप्नुयात्। यदि सूत्रे एजाद्योः इति पदं न स्थाप्यते चेत् प्र प्लस् इदिधत् तत्र किं भविष्यति, वृद्धि भविष्यति। प्रैदिधत् इति अनिष्टं रूपं तेन भविष्यति इति कृत्वा तत्र एजाद्योः इति पदम् अवश्यमेव भवेत्, आवश्यकम् इति तस्य अर्थः। अस्तु, तथा अग्रे वार्तिकानि अस्माभिः पठितानि। प्रथमं वार्तिकम् अस्ति अक्षाद् उहिन्याम् उपसंख्यानम्। अक्षे इति शब्दात् यदि उहिनी शब्द परे वर्तते चेत् तत्र किं वक्तव्यं, वृद्धिः वक्तव्या इति अर्थः। अक्षौहिनी इति तेन साध्यते वृद्धिं भूत्वा। ततः अग्रिमं वार्तिकं प्रात् ऊह ऊढ उढि एष एष्य एतेषु एवम् अर्थं कर्तुं शक्यते। अथवा
प्रादुहोढोढ्येष्येषु इति वार्तिकम्। प्रा इति उपसर्गात् एते शब्दाः परे भवन्ति। ऊहः, ऊढः, ऊठी, एषः अथवा एष्यः इत्यादि परे भवन्ति चेत् वृद्धिः कर्तव्या इति अर्थः। तृतीयं वार्तिकं ऋते च तृतीया समासे। यदि ऋते ऋत शब्द परे वर्तते चेत् किन्तु सः समासान्त शब्दः कीदृशः समास इति चेत् तृतीया तत्पुरुष समास। ततः किं भविष्यति? येन सुखेन ऋतः सुखार्थः तत्र वृद्धिः भविष्यति इति अर्थः। तृतीया इति पदं किमर्थम् उपयुक्तम् अस्मिन् वार्तिके? यदि तृतीये च समासे इति एव वक्तव्यं, किमर्थं तृतीया इति पदम् उपयुक्तम्? उच्यते परमश्चासौ ऋतः इति परमर्तः। परमश्चासौ ऋतः इति कर्मधारय न तु तृतीया तत्पुरुष इति भावः। टिप्पणी मया पठिता चेत् परमः इत्यत्र परम इति शब्दः अवशिष्यते, ऋतः इति अवशिष्यते। परम प्लस ऋतः अयं तृतीया तत्पुरुष समासः नास्ति। तृतीय तत्पुरुष समास संबंधी यदि ऋतः शब्द परे वर्तते चेद एव वृद्धिः। परम प्लस ऋतः अत्र समासः तु अस्ति किन्तु सः कर्मधारय अस्ति इति कृत्वा तत्र गुणादेशो भवति न तु वृद्धिः। अंतिमं वार्तिकं किं? प्रवत्सतर कंबल वसनार्णदशानां ऋणे। प्रशब्द उपसर्ग शब्द कंबल वसन ऋण दश इत्यादि शब्दानां परे यदि ऋणं शब्द वर्तते चेत् तदा किं भवति? वृद्धिः भवति। प्र प्लस ऋणं प्रारणं, वत्सतर प्लस ऋणं वत्सतरारणं, कंबल प्लस ऋणं कंबलारणम् इत्यादि तत्र टिप्पणी वर्तते, पश्यन्तु। आदिपदात् कंबलारणम् इत्यादिकं स्वीकर्तव्यम् इति अर्थः। कंबलारणं, वसनारणं, ऋणारणं, दशारणम् इति। अस्तु, अधुना अग्रिमं सूत्रं वर्तते उपसर्गाः क्रियायोगे। इदं सूत्रमस्ति। अनेन सूत्रेण उपसर्गसंज्ञा भवति। अस्तु, प्रादयः क्रियायोगे उपसर्गसंज्ञा स्युः। प्र आदयः नाम प्रादयः किं च ते अग्रे वक्ष्यते। प्र परा अप सम अनु अव निस् निर दुस् दुर् वि आं नि अधि अपि अति सु उत अभि प्रति परि उप एते प्रादयः सन्ति। प्र आदि तेषां भवति इति कृत्वा ते प्रादयः इति उच्यन्ते। सर्वेपि प्रादयः निपाताः भवन्ति किन्तु तेषां योगः यदा क्रियया सह वर्तते। क्रियायोगे एतेषां सर्वेषाम् अपि उपसर्ग इति संज्ञा भवति। यदा यदा उपसर्गात् प्राक् क्रियापदात् प्राक् एते वर्तन्ते तदा एते उपसर्गाः अथवा उपसर्गः इति नाम्ना ज्ञायन्ते इति अर्थः। सरलं सूत्रम् अस्ति, तत्कृते अधिकं चिन्तनीयं न। अत्र कदाचित् प्रश्नः स्यात् निस्निर् दुस् दुर् इति किमर्थं द्विवारं पठितं? वस्तुतः सकारस्य विसर्ग अथवा रकारस्य अपि विसर्ग एव भवति। नीः एव अवशिष्यते। नीः नीः तथैव दूः दूः चेत् किमर्थं? तद्विषये किञ्चित् दर्शयामि। अवगम्यते चेत् उचितमेव। अयं विषयः तु सरलः वर्तते, तथा क्लिष्टं। यत् पठितमासीत् एतत् नूतनं वर्तते।
उपसर्ग संज्ञासूत्रमस्ति उपसर्गः क्रियायोगे इति। एते सर्वेपि उपसर्गाः तस्य सूत्रस्य सरलः अर्थः प्रादयः ये भवन्ति यदि तेषां क्रियया सह योगः अस्ति चेत् तेषां सर्वेषां नूतनसंज्ञा भवति उपसर्ग इति। प्र इति उपसर्ग यदि क्रियया सह योगः तस्य वर्तते। अस्तु, यदि अर्थः समानः वर्तते कस्य निस्नेर् दुस्दूर् अर्थः तु अर्थदृष्ट्या तु समानमेव चेत् द्विवारं तेषां कथनं किमर्थं? वस्तुतः एकवारमेव भवेत्, आइदर निस् और नीर्, दुस् और दूर् इति भवेत् खलु। किन्तु वस्तुतः तत्र निलायते दुलायते इति रूपं साधनीयं भवति। तत्र एकं सूत्रं भवति उपसर्गस्य आयतौ, तत् त्रिपादिसूत्रं वर्तते, तत् असिद्धं भवति इति कृत्वा तत्र निरायते निलायते दुलायते इति रूपं साधयितुं न शक्यते इति कृत्वा एतेषु 12 उपसर्गेषु द्विवारम् इदं पठ्यते निस् निर् दुस् दुर् इति तस्य अर्थः। यदि नावगम्यते चेत् साक्षात् मेमरैस् कुर्वन्तु। प्रपरापसमानो निस् निर् दुस् दुर् वियाङ्नि अधि अपि अतिसु उत् अभिप्रति परिउप। निस्निर् द्वेधा उच्चार्यते चेत् नास्ति समस्या तत्र खलु। अस्तु, अग्रिमं सूत्रं वर्तते भुवादयो धातवः इति सूत्रं। धातुं पश्यन्तु, अस्माभिः संज्ञाप्रकरणं पठितं। संज्ञाप्रकरणं विहाय अपि तत्र बहूनि सूत्राणि तादृशानि सन्ति ये संज्ञां कुर्वन्ति। उदाहरणार्थं किम्? अदिङ्गुनः इति एकं सूत्रं, वृद्धिरादैच् इति अपरं सूत्रं, तथा एतदेकं भुवादयो धातवः, तथा पूर्वं सूत्रं यत् पठितम् उपसर्गः क्रियायोगे। एतानि सर्वाणि सूत्राणि संज्ञासूत्राणि भवन्ति। संज्ञाम् एतस्य नाम इदम् अस्ति इति वक्तव्यम् इति वदन्ति। अस्तु, चेत् धातुसंज्ञा केषाम् इति चेत् भू वा आदयः। भू इति एकः धातु, वा इति अपरः धातु। वस्तुतः भू इति कथनेन सर्वेपि धातवः तत्र आगच्छन्ति एव। भू आदि येषां तादृशाः सर्वेपि धातवः तत्र सम्मिलिताः अथवा इन्क्लूड् भवन्ति एव। चेत् वा इति किमर्थं स्थापितं तदेव पश्यामः। क्रियावाचिनः भू आदयः धातुसंज्ञाः स्युः। भू आदयः ये भवन्ति तेषां का संज्ञा? धातुसंज्ञा। कदा? क्रियावाचिनः ये भवन्ति ते। अस्तु, क्रियावाचिनः इति पदं तैः स्थापितं। क्रियावाचिनः इति किमर्थं स्थापितं? वस्तुतः भू इति शब्दः अस्ति खलु, तस्य भू इति शब्दस्य अर्थद्वयम्। एकः सः क्रियावाची अपि अस्ति, अपरः सत्ववाची अपि अस्ति। क्रियावाची नाम भू सत्तायाम् इस् धातु, a verb, भू भवति भू सत्तायाम्, भ्वादिगणस्थः धातुः। So it refers kriya. Bhu sattayam, this dhatu refers kriya. And there is one more bhu shabda which is not kriya vachi, which is sattva vachi. Now what is the sattva? Sattva means which shows linga and vachana. That is called sattva vachi shabda. So bhu dhatu is different from bhu shabda. Now here they have added kriya vachinah. There will be many words which can be dhatu also and which can be word also.
Like for example, bhu is verb as well as word. So when it is in kriyavachi artha, then that could be taken, that would be called dhatu. That's it. क्रियावाचिनः यदि भू शब्द तत्र वर्तते, भू आदि यदि वर्तते, आदि नाम others dhatus can be included, all dhatus can be included, right? ओके, सो क्रियावाचिना यदि भू अर्थ भू तत्र विद्यते तस्य धातु संज्ञा भवति अनेन सूत्रेण भुवादयो धातवः इति एकम्। तत्र सूत्रे भू वा आदयः इति उक्तं। भू अत्र अनेन दर्शयामि। भू इति एकः, वा इति एकः, तथा आदयः इति उक्तं। तत्र भू इति कथनेन सर्वेपि धातवः तु स्वीक्रियन्ते, वा इति किमर्थं स्थापितम् इति प्रश्नः चेत् तस्यापि उत्तरम् एवं दर्शयामि। वा इति धातोः अपि अर्थद्वयं भवन्तः जानन्ति। वा इत्यस्य अव्ययम् अव्ययरूपेण वयं युज्मः खलु। सः गच्छति वा अहं गच्छामि, अथवा अहं गच्छामि वा इत्यस्य अथवा किम् इति एक ओर् इति अर्थः भवति। किन्तु वा धातु यदि क्रियावाची भवति तदा तस्य धातु इति संज्ञा भवति। वा इति शब्दः यदि क्रियावाची भवति तदा तस्य धातु इति संज्ञा भवति। किन्तु वा इति तु अव्ययमस्ति, तस्य सत्वं न दर्शयितुं शक्यते। सत्वं नाम किं? लिङ्गं वचनम्। इदं तु अव्ययं वर्तते, विकल्पेन उपयुज्यते ओर् इति कृत्वा सः तु सत्तावाची नास्ति, सत्ववाची शब्द, इट इज नॉट सत्ववाची, इट इज अव्यय। सो बाय सेइंग क्रियावाचिनः, वेर इज दैट क्रियावाची शब्द? हियर क्रियावाचिनः। नाउ दिस काइंड ऑफ सत्ववाची भू आर एक्सक्लूडेड एंड अव्ययवाची वा इत्यादि शब्दास आर एक्सक्लूडेड। तो क्या किया इन्होंने? क्रियावाची ने ऐसा पद यूज करके जो जो क्रिया का वाचक है ऐसे शब्दों की धातु संज्ञा होगी। क्रियावाची ऐसा पद यूज करने से सत्ववाची का अपवाद हो गया तथा अव्यय का भी अपवाद हो गया। इतना सरल सरल अर्थ है। उन्होंने वा क्यों रखा? इसका अर्थ है उनको वा सदृश जो भी अव्यय है, अव्ययों का भी उनको क्या करना था? निगेशन करना था। उसके लिए उन्होंने सेपरेटली वा ऐसा कहा। नहीं तो भू तो सत्ववाची जितने भी शब्द है, सत्ववाची शब्दों का वहाँ ग्रहण तो किया गया। इन द सेंस सत्ववाची मतलब जो सत्ववाची नहीं है उन सब का निगेशन किया गया क्रियावाची जिससे। तो वा धातु क्रियावाची है, इसके लिए वा धातु का ग्रहण करेंगे। यदि वो अव्यय अर्थ में है तो उसका निगेशन किया जाएगा, उसको लिया नहीं जाएगा, उसको धातु नहीं कहा जाएगा, ऐसा अर्थ। ठीक है, अग्रिम। अधुना वृद्धि विधायकम अंतिमं सूत्रम, वृद्धि प्रकरण से अंतिमं सूत्रम। उपसर्गात् रति धातौ इति सूत्रम। उपसर्गात् रति धातौ, तस्य अर्थः कः? अवर्णान्तात् उपसर्गात् उरुकारादौ धातौ परे सति वृद्धिः एकादेशः स्यात् इति अर्थः। पूर्वपरयोः कैन बी इंक्लूडेड। नाउ व्हाट इज द पूर्वनिमित्तम? पूर्वनिमित्तम किम् अस्ति? अवर्णान्त उपसर्ग। यदि अवर्णात् उपसर्गात् परनिमित्तं किम् अस्ति? वक्तव्यं खलु। अनम्यूट कुर्वन्तु। ऋकारादौ धातौ। धातु कीदृशः धातु? यस्य आदौ ऋकार अस्ति। उदाहरणं किं? ऋच्छति। ऋच्छति नाम गच्छति।
प्र प्लस ऋच्छति इति उदाहरणम्। तत्र किं वर्तते? अवर्णान्त उपसर्ग अस्ति वा? अस्ति। प्र इति अवर्णान्त उपसर्ग, अकारान्त उपसर्ग अस्ति। तस्मात् परे किं स्यात्? धातौ स्यात्। धातुः अस्ति वा? ऋच्छति इति धातुः वर्तते, किन्तु सः कीदृशः स्यात्? ऋकार आदौ यस्य सः ऋकारादि। अस्य आदौ ऋकारः अस्ति वा? अस्ति चेत् कण्डीशन् अप्लै अत्र भवति। अकारान्त अथवा अवर्णान्त उपसर्गात् अथवा अवर्णान्तात् उपसर्गात् इति विशेषणम् उपसर्गस्य यदि ऋकारादि धातु उपरि वर्तते चेत् पूर्वपरयोः एकः वृद्धिः आदेशः भवेत् इति अर्थः। चेत् प्रऋच्छति इति वस्तुतः तत्र आद्गुणः इति सूत्रं प्राप्नोति। तस्य अपवादात्मकम् इदं सूत्र अस्ति, उपसर्गात् ऋतिधातौ इति। तेन किं भविष्यति? वृद्धिः भविष्यति। प्र प्लस आर् इति वृद्धिः अस्ति, स आ एकाकी न आगच्छति, रपरस्सन् प्रवर्तते। केन सूत्रेण? आकारः अथवा अकारः गुणवृद्धित्वेन आगच्छति, सः एकाकी नागच्छति, सः उरन् रपरः इति सूत्रस्य आधारेण सः सर्वदा रकारस्सन् प्रवर्तते। रकारस्सन् अथवा लकारस्सन्, अत्र ऋकारः आसीत् इति कृत्वा रकारस्सन् प्रवर्तते। प्रार्च्छति इति रूपम् अनेन साध्यते। प्रकर्षेण गच्छति इति तस्य सरलः अर्थः। इदं सूत्रं स्पष्टम्। अग्रे सरामः। अस्तु, अग्रिमं सूत्रमपि अस्माभिः पठितम् एव। पररूपसन्धिविषये सूत्रमस्ति एङ्गिपररूपम्। सूत्रार्थं पश्यामः। सरलः अर्थः पुनः। आत् उपसर्गात् एङ्गादौ धातौ परे सति इत्यादिकं भवन्तः योजयन्तु अधुना। यदा यदा सप्तमी दृश्यते, सप्तमी अस्ति चेत् परे सति इति वक्तव्यं। पर होने पर, आगे होने पर, ऐसा उसका अर्थ। किं भवति? पररूपम् एकादेशः भवति। अधुना इदं संधेः पञ्चमः प्रकारः पररूप। प्रथमः प्रकारः अस्मिन् प्रकरणे किम् आसीत्? यणसन्धि। द्वितीयप्रकारः कः आसीत्? अयादिसन्धिः। तृतीयप्रकारः कः? गुणसन्धि। चतुर्थः प्रकारः कः? वृद्धिसन्धिः। अयं तु पञ्चमः प्रकारः। किं? पररूपसन्धिः। अच् सन्धि मध्ये अपि एते प्रकाराः सन्ति। अस्तु, उदाहरणं किं? प्र प्लस एजते। वस्तुतः किं सूत्रं प्रवर्तते अत्र? कानि सूत्राणि अत्र उपयोक्तुम् अर्हामः? प्र प्लस एजते सामान्य सूत्रं किम्? अनम्यूट कृत्वा वदन्तु। So pra plus ejate will become prejate. It becomes prejate, but before that we need to use samanya sutram etc. Oh, a plus a. Oh, I see. आद्गुणः प्राप्नोति वा? आद्गुणः अपि प्राप्नोति। तत् प्राप्नोति। वृद्धिरेचि प्राप्नोति वा? वृद्धिरेचि। अधुना वृद्धिरेचि इति प्राप्यते, किन्तु तस्य बाधकम् इदं सूत्रम् अस्ति आत् उपसर्गात् इति उक्तम्। वृद्धिरेचि किं वदति? अवर्णात् कोऽपि अवर्णः स्यात्, सः उपसर्गात् एव उपसर्गस्थ एव स्यात् इति न। तस्य स्पेस् वर्धितं। वृद्धिरेचि इत्यस्य कृते अधिकं स्पेस् वर्तते कार्यं कर्तुं। ततः एचि इति उक्तम् आसीत्। अत्रापि किम् उच्यते? अत्र केवल एङ् उच्यते। पुनः अस्य प्लेस् किम् अस्ति? बहु लघु प्लेस् वर्तते खलु। एङ् आदौ तादृशः धातु एङ्गादौ एकारादि धातु ओकारादि धातु स्यात्। तदा किम् उच्यते? पररूपं भवेत्। पूर्वपरयोः
पररूपं भवति अथवा पररूप एकादेशः भवति इति अर्थः। चेत् तेन किं प्र प्लस एजते अकारः अपि गमिष्यति एकारः अपि गच्छति तस्य स्थाने वस्तुतः अत्र आद्गुण इत्येव न लेखनीयं तत्र वृद्धि अपि लेखनीया गुणवृद्धि प्राप्ते सति एवं लेखनीयं। लिखामि वा? गुणः अपि प्राप्नोति वृद्धिः अपि प्राप्नोति। एवम् अधुना अवगम्यते। गुण प्राप्नोति तस्य बाधकं वृद्धिसूत्रं वृद्धेः अपि बाधकम् इदं सूत्रम् अस्ति इङ्गिपररूपं। तेन किं पूर्वपरयोः स्थाने एकः पररूप आदेशो भवति। नाम अत्र परत्वेन विद्यमानः एकार आसीत् सः परत्वेन विद्यमानः एकार एव अत्र आनीयते। अकारः अपि एकारः अपि गमिष्यति उभयोः स्थाने एकः एव आदेशः शत्रुवद् भवति। सः अम् अपि निष्कासयति एम् अपि निष्कासयति तयोः स्थाने एकार एव अवशिष्यते। प्रेजते प्रकर्षेण एजते नाम प्रकाशते इति तस्य अर्थः। प्रकाशते एज धातोः प्रकाश इति अर्थः भवति। उप प्लस ओषति एव प्रक्रिया। आत् उपसर्ग वर्तते। आत् नाम किम्? अवर्णात् अवर्णान्त उपसर्ग अस्ति। तस्य परे एङ् अस्ति वा? ओङ् एङ् प्रत्याहार धातु संबंधी एङ् प्रत्याहार। चेत् धातुः तादृशस्य यस्य आदौ ऐदर् एकारः स्यात् अथवा ओकारः स्यात्। ओकारः लब्धः तेन किं भविष्यति? अत्र तु साक्षात् वृद्धिः प्राप्ता आसीत्। आद्गुणः वृद्धि प्राप्ते सति इदं सूत्रम् आयाति तद्बाधको भवति। गुणस्य अपि वृद्धेः अपि बाधको भवति। उपोषति पररूपं भवति। उपगच्छति इति एकः अर्थः अस्मिन् टिप्पण्यां दीयते। तथा समीपे ज्वलति। ओषति इति ज्वलति इत्यस्मिन् अर्थे एकः धातुः वर्तते। तत्र समीपे ज्वलति दहति इत्यपि अर्थः। दाहे इति तस्य अर्थः। अस्य सूत्रे किमपि प्रष्टव्यं वा? सूत्रार्थः अवगतः खलु? सरलं वर्तते। एतत् सूत्रं 2-3 वारम् अस्माभिः पठितम्। अधुना अग्रिमम् एकं सूत्रं वर्तते। पुनः संज्ञासूत्रम् अस्ति। इदं सूत्रं किं करोति? टी संज्ञां करोति। प्रातःकाले एव टी संज्ञां कुर्मः वयं। टी इति काचन संज्ञा। केन सूत्रमस्ति? अचोन्त्यादि टी इति सूत्रम्। अर्थः कः? अचां मध्ये यः अन्त्यः सः आदिः यस्य तत् टी संज्ञं स्यात्। अच् इति प्रत्याहारः। अच् प्रत्याहारे सर्वेपि स्वराः आगच्छन्ति। स्वराणां मध्ये इति तस्य अर्थः कर्तुं शक्यते। यः अन्त्यः वर्तते अर्थं द्वेधा अहं तस्य विभागं कृत्वा श्रावयामि। अचां मध्ये यदि तत्र बहवः अचाः भवन्ति तेषु अन्ते विद्यमानः यः अच् तस्य का संज्ञा? टी संज्ञा भवति इति एकः अर्थः। अपरः अर्थः अचां मध्ये यः अन्त्य सः आदिः यस्य। अचां मध्यः यः अन्त्यः। उदाहरण अत्र साक्षात् स्लैड् अस्ति एव तेन दर्शयामि स्पष्टं भविष्यति। रामः इति शब्दः। राम इत्यस्मिन् शब्दे रकार उत्तर आकारः वर्तते जकार उत्तर अकारः वर्तते। नाम अच द्वयम् अस्ति। अचां मध्ये यः अन्त्यः अयम् अन्त्यः खलु। अन्त्यः यः विद्यते तस्य का संज्ञा भवति? टी संज्ञा भवति इति अर्थः। एकः अर्थः। अपरम् अर्थं यदि
अचां मध्ये यः अन्त्यः भवति, राजन् इति शब्दः, राजन् मध्ये अपि आकारः वर्तते, अकारः विद्यते, अच् द्वयम् अस्ति, तस्य अन्ते विद्यमानः अकारः कः? अयम् अकारः अन्ते विद्यते। सः आदिः यस्य, सः कस्य आदिः वर्तते? नकारस्य आदि वर्तते। नाम किम्? अ प्लस् न इति समूहस्य का संज्ञा भविष्यति? अण् इत्यस्य टी संज्ञा भविष्यति इति अर्थः। अन्त्यः यः अच् तस्यापि टी संज्ञा, अन्त्यविद्यमानस्य पदस्य यदि एतादृशः अच् वर्तते, नाम यस्य अन्ते हलन्त्य व्यञ्जन इत्यादिकं भवति, व्यञ्जनं यदि भवति, तस्य समूहस्य अपि का संज्ञा भवति? एकम् उदाहरणं, सुपथिन् इति शब्दः। सुपथिन् इत्यस्मिन् शब्दे इत् संज्ञक टी संज्ञक किं किम् अस्ति इति वक्तव्यम्। सुपथिन् इन् इत्यस्य टी संज्ञा वर्तते। लक्ष्मी इति शब्दे टी संज्ञक कः? केवल दीर्घ इ खलु। लक्ष्मी चेत् एवमेव अवगन्तव्यं। राजन् इत्यत्र अन्, सुपथिन् इत्यत्र इन्, अन्तिमः अच्, तस्मात् यदि किमपि व्यञ्जनम् इत्यादिकं भवति चेत् तस्यापि स्वीकारः कर्तव्यः इति अर्थः। अस्तु, अस्य उपयोगः कुत्र वार्तिकम् अस्ति? शकन्ध्वादिषु पररूपं वाच्यं, पररूपं वार्तिकम् अपि करोति। गतसूत्रं किं वदति? इन् प्रीवियस् सूत्र वी हैड सीन एङ्गि पररूपं, वर्णात् अथवा आत् उपसर्गात् एङ्गादौ धातौ यदि परे विद्यते चेत् तस्य पररूपं भवति पूर्वपरः। इदं किं वदति? तत्र कश्चन गणः वर्तते, शकन्धु इति शकगण वर्तते, शकादिगण। तस्मिन् गणे बहवः शब्दाः इन्क्लूड् भवन्ति। ततः किम् उच्यते? शकन्धु आदिगणेषु टी संज्ञक पूर्वपरयोः स्थाने पररूप आदेशो भवति इति अर्थः। उदाहरणं किं? शक प्लस अन्धु। शक इति शब्दः शकादिगणे पठ्यते खलु। तस्य परे यदि कश्चन शब्दः आयाति चेत् पूर्वपरयोः स्थाने पररूपं भवति। तेन किं? शक् इत्यत्र विद्यमानः अकारः, अन्धु इत्यत्र विद्यमानः अकारः वस्तुतः आद्गुणः अकस्सवर्णे दीर्घः प्राप्नुयात्, किन्तु तस्यापि अपवादात्मकम् इदं सूत्रं वार्तिकेन पररूपं क्रियते। शकन्धुः इति अनेन साध्यते। तथैव कर्क इति शब्दः अस्मिन् एव गणे पठ्यते। कर्क अधिक अन्धुः, कर्कान्धुः इति न भवति, कर्कन्धुः इति भवति। तथैव मनस् इति शब्दस्य टी संज्ञक किं वर्तते? टी संज्ञक भागः कः? मनस् इत्यत्र अस् इति भागः, सः टी संज्ञां प्राप्नोति। तस्य टी संज्ञक यः अस् भागः तथा अग्रिमः इ, तयोः मध्ये पूर्वपरयोः मध्ये किं भवति? पररूपम् आदेशः भवति। नाम किम्? अस् इति टी संज्ञक भागः आसीत्, सः अपि गच्छति, इकारः अपि गच्छति, अत्र इ इति पररूपत्वेन आयाति। तेन किं? ईशा इति रूपं साध्यते इति। दिस frequently this example is asked in NET exam, because they know whenever we want to make Manisha, we will think about Mani plus Isha, but it is Manisha, Manas plus Isha, Pararupa Sandhi. It is not Dirghadesha Sandhi. And last example is Marta plus Andah, it becomes Martanda. Martanda चे तापहीन पसायदानं ज्ञानेश्वर महाराज खलु। मार्तण्डः सूर्यः। अद्य एतावता अलम् एकं कार्यमस्ति मम कृते। श्वः पुनः मिलामः। So will you drop the slides when you get a chance for yesterday and today? Whenever you get a chance. Thank you so much. This helps a lot. धन्यवाद धन्यवाद महोदय।